वनमा जानुहुन्थ्यो गोपनीयहरू सबै मिलेर भगवानको महिमाहरू गान गर्दथे। त्यो मिलेर गाउने किसिमको छ। त्यही पनि हामी आफैले भन्छौँ होइन, सबै गोपीहरू मिलेको। यहाँ चाहिँ हामीले श्री शुक उवाच अथ पञ्चत्रिंशोऽध्यायः गोप्यः कृष्णे वनं याते तमनुद्रुतचेतसः कृष्णलीला प्रगायन्त्यो निन्युरुदुःखेन वासरान् गोप्य ऊचुः वामबाहुकृतवामकपोलो बल्लितभ्रुरधरार्पितवेणुं कोमलाङ्गुलिभिराश्रितवागं गोप्यनीरयति यत्र मुकुन्दः व्योमयानवनिता सा सिद्धैर्विस्मितास्तदुपधार्य सलज्जाः काममार्गणसमर्पितचित्ताः कस्मलं ययुरपस्मृतनिव्यः हन्तचित्रमबला शृणुतेदं हारहासुरसि स्थिरविद्युत् नन्दसूनुरयमार्कजनानां नर्मदो यरिः कूजितवेणु वृन्दसो व्रजवृषामृगगावो वेणुवाद्यहितचेतसारात् दन्तदष्टकमलाधृतकर्णा निवृता लिखितचित्रमिवासन् बर्हिणस्तव कधातु पलाशरे बद्धमल्लपरिवर्ह विडम्बः परिचिते सबलालिशगोपैर्गासमाहयति यत्र मुकुन्दः तर्हि भग्नगतया सरितो वै तत्पदाम्बुजरजो निरनीतं श्रियतिर्वयमिवावह पुण्यः प्रेमवेपितभुजास्तिमितापः अनुचरैः समनुवर्णितवीर्य आदिपुरुषैवाचलभूतिः वनचरो गिरितटेषु चरन्ति वेणुना भयति गासयदाहि वनरतास्तरवात्मनि विष्णुं व्यञ्जयन्त्यैव पुष्पफलाढ्या प्रणतभारविटपामधुधाराः प्रेमनिष्ठतनवाससृजुष्म दर्शनीयतिलको वनमाला वेणुवा वेणु दिव्यगन्धतुलसी मधुमत्तैः अलिकुलैरलघुगीतमभीष्टम् आद्रियन्यरिः सन्धितवेणुः सरसि सारसहंसविहङ्गाः सारुगीतहितचेतस एत्य हरिमुपासतते यतचित्ताः हन्तचिमीरितदृशोधृतमौनाः सह बलस्रगवतं सविलासः सानुसूक्षितिवृतो व्रजदेव्यः हर्षयन्यरिः वेणुरवेण जातहर्षौ परम्भति विश्वम् महदतिक्रमणसङ्कितचेता मन्दमन्दमनुगर्जति मेघः सुहृदमभ्यवरसद सुमनोभिः साधया च विदधत् प्रतपत्रं विविधगोपचरणेषु विदग्धो वेणुवाद्यवरुधा निजशिक्षाः तव सुता सति यदाधरबिम्बे दत्तवेणुरनयत स्वरजातिः सवनसस्तदुपधार्य सुरेशाः सत्र सर्वपरमेष्टिपूर्णाः कवय आनतकन्धरचित्ताः कस्मलं ययुरनीक्षिततत्त्वाः निजपदाब्जतलैर्ध्वजवज्र नीरजाङ्कुशविचित्रललामैः व्रजभुवासमयं पुरतोदं वर्ष्मधूर्यगतिरीडितवेणुः व्रजति तेन वयं सविलास वीक्षणार्पितमनोभववेगाः कुजगतिं गमिता न विदामः कस्मनेन कवरं मसनं वा धूमलम् मणिधरा क्वचिदा गणयन्गाः नहीं मणिधरा क्वचिदा गणयन्गाः मणिधरः मालयादैतगन्धतुलस्याः प्रणयिनोऽनुचरस्य कदांसे प्रक्षिपन् भुजमगायत यत्र कुलितवेणुरववञ्चितचित्ताः कृष्णमन्वसत कृष्णगृहिण्यः गुणगणार्णमनुगत्य हरिण्यो गोपिका इव विमुक्तगृहासाः कुन्ददाम कृतकौतुकवेषो गोपगोधनवृतो यमुनायां नन्दसूनुरनघे तव वत्सो नर्मदा प्रणयिनां विजहार मन्दवायुरुपवात्यनुकूलं मानयन्मलयजस्पर्शेन वन्दिनस्तदुपदेव गणाय वाद्यगीतवलिनी परिबभ्रो वत्सलो व्रजगवामि दग्ध्रो मन्द्यमानचरणकपिवृद्धैः कृष्णगोदनं भूय दिनान्ते गीतवीणरनुगीर्तिः
उत्सवं श्रमरुचापि दृशीनाम् उन्नयन् पुररजस्फुरितस्रक् दित्सयेति सुहृदासि स एषः देवकी जठरभूगुरुराजः मदविभूर्णितलोचनैः सन्मानदः स्वसुहृदां वदमानि वदरपाण्डुवदनो मृदुगण्डं मण्डयन् कनककुण्डलक्ष्म्या यदुपतिर्द्विरदराजविहारो यामिनीपतिरिवै स दिनान्ते मुदितवक्र उपयाति दुरन्तं मोचयन् व्रजगवां दिनतापम्। श्री सुत उवाच एवं व्रजस्त्रियो राजन् कृष्णलीलानुगायतीः रेमिरेह सुतच्चित्ताः तन्मनस्काः महोदयाः रेमिरेह सुतच्चित्ताः तन्मनस्काः महोदयाः। श्रीहरये नमः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वृन्दावन क्रीडायां गोपिका युगलगीतं नाम पञ्चत्रिंशोऽध्यायः। करुणां गृहीत्वा श्रीरङ्गरूपा सहसा विराज श्रीकृष्णचन्द्र भगवान् को श्रीमद्भागवत महापुराण को सप्ताह ज्ञान महायज्ञ को अधिष्ठाश्वर वर्गको प्रसङ्ग छ। अब पाठ सुन्नु होला। हाम्रो श्री विक्रमदेव गुरुदेवबाट उपन्यास गरियो। श्रीमद्भागवत महापुराणको ओम नमो भगवते वासुदेवाय श्रीसुखवच तदभयागतो गौतमधिष्ठोविशास्त्र महिं महाकुलकाय गन्तव्यं गुरविचितां दीक्षतां रममाला धरधरं परागविजन्मन् उद्यम्य पुत्रवक्त्र